திருச்சிற்றம்பலம். தென்னாடுடைய சிவனே போற்றி, எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி. ஸ்ரீஹாலாஷ்ய மாகாத்மியம் 31வது அத்தியாயம். ஏகத்ரிம்ஷோऽध्यायः. ऋषयः. भक्तानुग्रहदक्षस्य सुन्दरेशस्य वैभवम् भूयोऽपि कथयास्माकं क्रमात् प्राप्तं घटोद्भव. अगस्त्यः. लीलया तायया विप्र पत्नीवदनिरूपणम् अकरो सुन्दराधीशस्तां लीलां कथयामि वः. प्राप्ते शम्भोस्तु सायुज्यं राजशेखरभूपतौ कुलोत्तुङ्गमहिपालो मधुरानायको भवतु. देवब्राह्मणभक्तस्य सदाश्वाचारतत्परः प्रजा सन्तोषयामास सर्वत्रावस्थिता मुधा. सुन्दरेशस्य तद्ध्यात्वा व्यत्यस्तानन्दताण्डवम् राजकार्याणि सर्वाणि कुलोत्तुङ्गकः सदा व्यधात्. तस्यायुतं कलत्राणाम् अभूत् सौन्दर्यसंयुतम्. प्रत्येकं षट्कुमारास्तु सञ्जाता सम्पदा सह अनन्तगुणपाण्ड्यस्तु तेषां ज्येष्ठतमः स्मृतः. अनन्ते सद्गुणैर्युक्तः पितुराङ्गमलङ्कयन् तैः पुत्रैः सहितः सम्राट् षष्टिसहस्रसम्मितैः उवास मधुरापुर्यां मुदा किल परिग्रहतैः. तदा श्रीमन्नवपुरे वसन् कश्चिद्विजोत्तमः वनितां स्वां समादाय बालकं स्तन्नन्दयम्. आलास्यपुरं मध्यस्थम् आययौ स्वशुरालयं. मध्ये मार्गं तृषात्तस्सन् वडमूले स्थितो भवतु. श्रान्त्या तद्वनिता शेते तत्र बालेन संयुता. द्विजपानीयमाधातुं स ययो त्वरया अन्वितः. व्याधेन केनचित् क्षिप्तः शरपूर्वं शुकं प्रति पत्रे सक्तो सम्भमानो न्यपतद्वायुना श्रियाम्. तक्षणाद्वयसुरासीत् सा बाणपादप्रवेगतः. पानीयमानीय जवात्पर्दा आगत्यवलोक्यताम्. वृषमाधाट्य पाणिभ्यां मुहुर्वक्षस्वमुन्नतम्. अत्यन्तं रोदनं कुर्वन् स तस्या सौन्दर्यसद्गुणान् स्मृत्वा संहृत्वा अतिशोकाब्धो मूर्छामापनिमज्य सः चिरं परवशो भूत्वा शेते काननभूतले. मुहूर्तमात्रे दिक्रान्ते समुत्थाय द्विजोत्तमः कञ्चिद्वयतां समत्राक्षीत् पक्ष्यन्वेषणतत्परं. बलात् गृहीत्वा तं केशे द्विजयेवमभर्त्सयतो. भोपुलिधातममात्रस्तां किमर्थमहनः स्त्रियम् इत्युक्त्वा ताडयत्कण्डं व्याधस्य च पुनः पुनः. अत्यन्तभीतिसंयुक्तः स च विस्मितमानसः. अहनं नैव नाथाहं तमेवम्भो निरूपय इत्युक्तो तद्विजः शीघ्रं तमाधाय नृपान्तिकं. प्राप्य चुक्रोश स शुशुरत्यन्तं प्ररुरोध च. किमेधतिप्यपृच्छं स्तन्मन्त्रिणः क्लेशितं द्विजं. सोऽभ्यप्रविदयं योध अहनतेनां ममाबलाम् इति श्रुत्वा विस्मितास्ते सद्यो गत्वा नृपाय च सर्वं विज्ञापयामासु. ब्राह्मणे नेरितं वचः कुलोत्तुङ्गोऽपि सहसा बहिर्निर्गत्य तं द्विजं दृष्ट्वा मृतकलत्रेण
सहितं च सबालकम् आश्वास्यात्यन्तशोकार्तं किमेतदिति पृष्टवान् द्विजस्तु पूर्ववत् व्याधं दर्शित्वा तत्कृतम् व्याधोऽपि नाहं कृतवान् नित्याह ब्राह्मणी वदम् संशयाविष्टचित्तः सन् कुलोत्तुङ्गमहीपतिः अधिशोकार्थमाश्वास्य चाटुभिर्वचने द्विजं बभ्रज सान्त्वपूर्वं तं व्याधञ्जनयद्गोविदः त्वं च ब्रूहि व्याध सत्यं केन यमफलासहता त्वामहं न हनिष्यामि प्रीतस्वत्सत्यवाक्यतः इत्युक्तोऽपि पुनर्व्याध एवमाह नृपं प्रति नैव तामहनं नाथ निरूप्याम्यां कुरु प्रभो इति व्याधो अब्रवीद्भीतः प्रस्विन्नावयवैद्युतः राजा तद्वचनं श्रुत्वा सान्त्वयन् द्विजम् अब्रवीतो ब्रह्मन् सावेवमाह निरूप्य विनिहन्मितम् सद्यो गत्वा दह प्रेतं विधिर्हि दुरतिक्रमः तथा करिष्येद्युक्त्वा गते ब्राह्मणपुङ्गवे प्रहारं कारयित्वा च मुष्टिभिर्किङ्करैः स्वकैः बन्धयित्वा शृङ्खलाया पादौ पाणि च तस्य तु समूलञ्चोन्मूलयिष्ये कारगेहं व्रजात्य वै इत्युक्त्वा प्रेषयित्वा तं कृताव्याधं महीपतिः मन्त्रिभिः चिन्तयामास विद्विद्भिषद्विजोतमैः कर्तव्यं कार्यमज्ञात्वा बहुचिन्तासमन्वितः हालास्यनाथो भगवान् अस्माकं कुलदैवतम् अद्भुतं ताण्डवमभिमर्पित्रतं पुरोकरात् इदानीं मम कर्तव्यं सर्वज्ञो वक्ष्यति प्रभुः इति निश्चित्य मनसा कुलोत्तुङ्गमहीपतिः सत्यस्नात्वा महातीर्थे सुमीनाक्षीं प्रणम्य च मूललिङ्गं च संसेव्य सभां प्राप्यात् राजतीम् व्यत्यस्तनृत्तकर्णध्वजकर्तारमेश्वरं नत्वा साष्टाङ्गपञ्चाङ्गत् त्र्यङ्गैः शम्भुं पुनः पुनः स्तुत्वा च विविधैः स्तोत्रैः जप्त्वा प्रसादमन्त्रकं भक्त्या विज्ञापयामास देवदेवं गृह्णानिधिं निरवध्यं जीवतो मे देवाद्यावत्यमागतम् इति कर्तव्यदीक्षाना शून्यसंशयितो भवम् एतन्निरूप्य सहसा मम भक्तुं त्वमर्हसि इत्युक्त्वा साञ्चलिस्तस्थौ सुन्दरेशस्वरसन्निधौ तदा शरीरिणि वाणी प्रादुर्भूताति सुस्वना राजशेखरसत्पुत्र कुलतुङ्गार्तरात्रके नगरीशोतन्नव्याजान् निर्गत्य च पुरात् बहिः सञ्चर त्वं खड्गपाणिर्मध्याह्नेन च निर्भयः सन्दिग्धं तव यत्कार्यं करिष्ये कतः संशयम् इति श्रुत्वा शम्भुवाक्यम् अभिनन्द्य मुहुर्मुहुः आत्मीयं निलयं प्राप्य भुक्त्वा विप्रेण संयुतः निशि निर्गत्य सहसा पर्यटन् परितः पुरीं बहिर्निभवनक्षेत्रादुत्पादं वैश्यवीदिकाम् सम्प्राप्य सञ्चरन् साम्रान् क्वचिदेकत्र तस्तिवान् विवाहोत्सवसम्भूत सम्भ्रमस्य करीयसः भवनस्य प्रतिहार वेदिकायां स्थितावुभौ यमधूतो घोररूपो भाषमाणो परस्परम् अध्यन्तकृष्णवर्णाङ्गौ तालवद्दीर्घविग्रहौ दंशाभिममुखौ क्रुद्धौ पुरुषौ समलोकयतु काव्येथाविति विज्ञातुं
तिरोभूय स्थितो भवतु। पुरा कृतानि कृत्यानि बहुन्युक्त्वा पुनः पुनः अद्यैव कन्या वोढारं गृहीत्वा यममन्दिरम् अवाभ्यां सम्प्रदातव्यम् इत्याहतुरुभौ तदा ताण्डवेशं हृदि ध्यात्वा श्वेष्टदं दृढमानसः राजा ददन्तिकं प्राप्य निर्भय पृच्छति स्म तौ मया श्रुतं युष्मदुक्त उद्वाहेद्य मनोहरे जामातु प्राणहरणं युवाभ्यां क्रियते कथं तावुभौ यमदूतौ तं प्राहतुर्वीक्ष्य विस्मितौ शृणु राजन्महावीर हनेनोपायमद्भुतं पाणौ गृहीते कन्याया जामात्रमुदितात्मना चन्दीहन्त्री ह्रस्वतीक्ष्ण श्रुद्धाभ्यां सहितास्तिघौ आवां वेगेन तां गां च विसृजावः सुबन्धितां मुक्ता सा शीघ्रमागत्य तं बृहृत्य वदिष्यति तस्यासून् सद्य आदाय गमिष्यावो न संशयः मरेण चोदिते काले तृणं वज्रोपमं भवेतु अद्य प्रातर्द्विजदुर्वरमूले मनोहरा पुरा व्याधविसृष्टेन पत्रिणा पत्रलम्बिना हता आवाप्यान्तु तत्प्रपर्ता पानीयार्थं तदा गतः इति तद्वचनं श्रुत्वा तमाहूय द्विजं जवत् तिष्ठात्र त्वं त्रिभोव्य वचनं यमदूतयोः शृणु सर्वं द्विजवर नृप एवं तम् अब्रवीत् तत्र स्थिते द्विजवरे सावधानेन चेतसा श्रीमन्हालास्य नाथस्य शम्भोराज्ञा प्रचोदितौ आहतुर्यमदोक्तौ स्तौ स्वकृत्यानि पुनः पुनः तयोर्मध्ये कर्षिताः सविक्रमणोत्तमम् सखे कर्षिन्महादन्ति निर्व्याजेन हतो मया सिंहकर्षिन् नृपा कर्षित् सार्वभौमोऽपि संहृतः इति श्रुत्वा वचः सख्युरन्यप्राग स्वविक्रमं पुरा स्वजैवेन्दुमती द्विजपत्नी मया हृता ब्राह्मणा क्षत्रिया वैश्यास् शूद्रसङ्करजातयः मृगभक्ष्यादयः शान्ये जन्तवः संहृता मया अद्यैव धर्मराजस्य शासनाद्वडमूलगा व्याधक्षिप्तो बाणेन वडपत्रावलम्बिना संहृता ब्राह्मणि वक्ष पादितेन नभस्वतां प्राप्ते मरणकाले तु पीयूषं च विषायते गभाढ्य चण्डया हत्वा जामतरमिमं धृतम् आवाभ्यां हि प्रयातव्यं कृते कालविलम्बने चित्रगुप्तेन सहितो नातकोपं करिष्यति इत्युक्तं यमदूताभ्यां श्रुत्वा प्राह महीपतिः ब्रह्मन् त्वया श्रुतं वाक्यं यत्तथ्यं यमदूतयोः दृष्ट्वा जामातृवृद्धान्तं यास्याव इति तत्र सः द्विजेन सहितस्तस्थौ तयोर्वाक्यं परीक्षितुं पुनरभ्याहतुस्तौ द्वौ यमदूतौ परस्परं श्रीमद्वारणासी पुण्या पञ्चक्रोश सविस्तृता अस्माभिर्न प्रयातव्या धर्मराजस्य शासनात् श्रीमद्दक्षिणकैलास पञ्चक्रोशेन संमितः तत्रापि न प्रयातव्यं कालहस्तीशवैभवात् पुण्डरीकपुरं रम्यं सार्धयोजनयान्वितम् अध्यन्तपरिशुद्धं तन्न प्रयातव्यमेव हि भूलोकशिवलोकाख्यं क्षेत्रमध्यद्भुतं परम् मूललिङ्गस्य निलयं योजनद्वयविस्तृतं
न गन्तव्यं गन्तव्यम् अस्माभिः शासनात् प्रभोः सर्वत्र शिवलिङ्गानां परितक्रोशमात्रकं विहाय सञ्चरिष्याव आवां नाथस्य शासनात् एवं यमबडाभ्यां तु सम्प्रोक्ते क्षेत्रवैभवे कुलोत्तुङ्गस्य विप्रस्य श्रुत्वा सन्तुष्टमनसो पाणिना पाणिमबध्य दिष्टतस्तौ परस्परम् अथ भैर्याधयो नेदुः पाणिग्रहणमङ्गले घोषं शृण्वोन्मोच्य यन्त्रमागत्य शिरसा भृशं जामातरं प्रजज्ञे गौर्यसुरासिद्धतैव सह हासेति शुक्रुषु सर्वे कल्याणार्थं समागताः धीरभूतो यमपडौ ब्राह्मणो विस्मितो भवतो द्विजेन्द्रेण नरेन्द्रोऽपि स्वालयं सहसाययो नीत्वा रात्रिं प्रभाते तु मन्त्रिभ्यो कथयक्रमात् निखिलं रात्रिवृत्तान्तं हालाशेश्वरकारितं श्रुत्वा सर्वे मन्त्रिणश्च कुलोत्तुङ्गमहीपतिं प्राहुः प्रशस्य बहुधा प्रमदोपरितान्तराः सार्वोदुङ्गगुणोपेत कुलोत्तुङ्गमहाप्रभो ताण्डवं कृतवान् शम्भुस्त्वद्भितुर्महद्धद्भुतं तवाप्यनुग्रहं त्वद्य हालाशेष करोति च एवमुक्ते मन्त्रिभिस्तु पुनः महीपतिः शम्भुना अवद्य मेधन्मे क्षालितं सुन्दरेण च हालाशयशास्त्रयफलं प्राप्तमासीन्मयाधुना इत्युक्त्वा सचिवैः सार्धं सन्तुष्टपाण्ड्यभूपतिः बन्धनान् मोचयित्वा तं व्याधमाहूय पार्थिवः अज्ञात्वा तव पीडात्य कृतास्माभिः क्षमस्वताम् इत्युक्त्वा तञ्च सन्तोष्य दत्त्वा बहुधनानि च प्रेषयित्वा तविप्राय विवाहार्थं धनं बहु प्रदाय प्रेषयामास कुलोत्तुङ्गप्रतापवान् सोऽपि गत्वा कृतोद्वाह सुखमास्ते स्म पुत्रवान् राजापि प्रीतहृदयः प्राप्य रूप्य सबान्धरं श्रीमत्सुन्दरनाथस्य प्रणम्याद्भुतताण्डवं मकुटादीनि चित्राणि प्रदाय भरणानि च अनुग्रहाय जगतां दक्षिणस्योद्धृतस्य च श्रीमदशम्भुपादस्य मञ्जीरमपि मञ्जुलं कडकञ्च गजपडं नवरत्नविचित्रितं समर्प्य भक्तिसम्पन्नः सर्वसम्पत्समन्वितः सार्धं कलत्रैपुत्रैश्च सुभोगाननुभूय च सुखेन मधुरापुर्यां चिरमासीत् स भूपतिः पञ्चविंशातु लीलेयं पञ्चकृत्य विनोदिनः पठिता वा श्रुता पुंसां पञ्चत्वभयनाशिनी इति श्रीस्कान्दे महापुराणे अगस्त्यसंहितायां हालास्यमाहात्म्ये विप्रवनितावतनिरूपणं नाम 31. नमः पार्वतीपतये हर हर महादेवा तेन्नाडुடைய சிவனே போற்றி எந்நாட்டவர்க்கும் இறைவா போற்றி போற்றி ஓம் நம சிவாய திருச்சிற்றம்பலம்